शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते। सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्थिता मुखे ददामासगो सृजामसि। ॐ श्रीमहालक्ष्मीदेव्यै नमो नमः। आनन्दकर्पूरतेजो नीराजनं दर्शयामि। नीराजनान्ते शुद्धाचमनीयं समर्पयामि। कुटुम्बस्य वेदपुरुष परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे श्री महालक्ष्मी श्री लक्ष्मीनारायण देवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे वेद आशीर्वचनानि करिष्ये। ॐ यो वैतां ब्रह्मणो वेद अमृतेनावृताम्बुरीम् तस्मै ब्रह्म च ब्रह्म च आयुः कीर्तिम् व्रजाम् ददुः। भागधेयेनैवैनम् मृडयति ब्राह्मणादिशेज उद्धरेत्। ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनम् देवताभिरुद्धरति। यावतीर्वै देवतास्ताः सर्वा वेदविद्ब्राह्मणे वसन्ति। तस्माद् ब्राह्मणेभ्यो वेदविद्भ्यो एतदेता एव देवताः प्रीणाति। श्रियमेवावरुन्धे शीते वाते पुनर्निवेत्याः। क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे। शतमानम् भवति शतायुः पुरुषः शतेन्द्रिय स्यवेन्द्रिये प्रतितिष्ठति। श्रीवेदपुरुष परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे श्रीलक्ष्मीनारायण देवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे श्री महाकाली महालक्ष्मी महासरस्वती त्रिशक्ति देवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे अपमृत्युदोष परिहार द्वारा निरोग शतायुष्याभिवृद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु। यजमानस्य गृहे धन कनक वस्तु वाहनादि समृद्धि सिद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु। यजमानस्य गृहे अलक्ष्मी परिहार द्वारा अष्टलक्ष्मी स्थिरनिवास सिद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु। यजमानस्य व्यापारे व्यवहारे सर्वदा सर्वत्र दिग्विजय सिद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु। यजमानस्य सकलकार्य दिग्विजय सिद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु। वेदपुरुष परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे आचन्द्रतारार्क्वं वंशाभिवृद्धिरस्वति। श्रीमतो महान्तो न गृह्णन्तु।